ఓం నమ శివాయ. శివానంద లహరిలో 11వ శ్లోకం నుండి 20వ శ్లోకం వరకు నేర్చుకుంటున్నాం. వటుర్వాగేహి వాయతిరపి జటీ వా తదితరో నరో వాయ కంచిద్భవతు భవ కిం తేన భవతి యదీయం హృత్పద్మం యది భవదదీనం పశుపతే తదీయస్త్వం శంభో భవసి భవభారం చ వహసి. गुहायां गेहे वा बहिरपि वने वा दृशिखरे जले वह्नौ वा वसतु वसते किं वद फलं सदा यस्मै वातः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी च सुखी. असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्दं परमकृपया पातुमुचितं मदन्यः को दीन स्तवकुपन रक्षाति निपुणा स्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते. प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमोक्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैन क्षन्तव्याः शिवमदपदार्चा सकलाः प्रयत्ना तर्कव्यं मदवनमियं बन्धुसरणिः. उपेक्षो नो चेत् किं न हरसि भवध्यानविमुखां दुरासा भूयिष्ठां विधिलिपिमसक्तो यदि भवान् शिरस्तः द्वैदात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं कनकमुखे नैव लुलितं. विरिञ्चित् दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कं संरक्ष्यं सकलभुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्ष व्यापार स्वयमपि च दीनावनपरः. फलाद्वा पुण्यानां मयि करुणया त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां सदयति नमस्तं भ्रमजुषां निरीपानं श्रेणी निजकनकमाणिक्यमकुटैः. त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्तन्मूलां पुनरपि भजन्ते हरिमुखाः. कियद्वा दाक्षिण्यं तव शिवमदासा च कियति कदा वा मद्राक्षां वहसि करुणापूरितदृशा. दुरासा भूयिष्ठे दुरिदिगवद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चे तव शिवकृतार्धाः खलु वयं. सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्यासा साका स्वटति झटति स्वैरमभिलः कपालिन् भिक्षो मे हृदयकविमत्यन्तचपलं दृढं भक्त्वा बद्ध्वा शिव भवदधीनं कुरु विभो. ओम नमः शिवाय. हर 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 महादेव शंभो शंकर.